कल्याणं नो विधत्तां कटकतटलसत्कल्पवाहिनी कुञ्ज क्रीडा संसक्त विद्याधरनिवह वधूगीतरुद्रापदानः तारैर्हेरम्बनादैस्तरलित निनदत्तारकारादिकेकी कैलासशर्वनिर्वृत्यभि जनकपद सर्वदा पर्वतेन्द्रः यस्य प्राहुस्वरूपं सकलदिविशदा सारसर्वस्वयोगं यद्येषु शार्ङ्गधन्वा समजनि जगतां रक्षणे जागरूकः मौर्वीदर्वीकराणामपि च परिवृढ ऊस्रयी सा च लक्ष्यम् सोऽव्यादव्याजमस्मान शिवभिदनिशं नाकिनां श्रीपिनाकः आतङ्कावेगहारि सकलदिविशदामङ्घ्रि पद्माश्रयाणां मातङ्गाद्युग्रदैत्यप्रकर तनुगलद्रक्तधाराक्तधारः क्रूरसूरायुतानामपि च परिभवं स्वीयभासा वितन्वन् घोराकारकुठारो दृढतर दुरिताख्याटवीं पाटयेन्नः कालाराते कराग्रे कृतवसतिरुरश्याणतातोरिपूणां काले काले कुलाद्रिप्रवरतनयया कल्पितस्नहलेपः पायान्नपावकार्चिः प्रसरसखमुख पापहन्तानितान्तम् शूलश्रीपादसेवा भजनरसजुषां पालनैकान्तशीलः देवस्याङ्काश्रयाय कुलगिरिदुहितुर्नेत्रकोणप्रचार प्रस्तारानत्युदारान् पिपटिषुरिव यो नित्यमत्यादरेण आधत्ते भङ्गितुङ्गैरनिशमवय वैरन्तरङ्गं समोदम् सोमापीडस्य सोऽयं प्रदिशतु कुशलं पाणिरङ्गकुरङ्गः कण्ठप्रान्तावसज्जत्कनकमय महाघण्टिका घोरघोषै कण्ठारावैरकुण्ठैरपि भरितजगच्चक्रवाळान्तराळ चण्डः प्रोद्यण्डशृङ्गककुद कवलितोत्तुङ्गकैलासशृङ्गः कण्ठे कालस्य वाह शमयतु शमलं शाश्वतः शाकरेन्द्रः निर्यद्यानाम्बुधारा परिमलतरलीभूत लोलम्बपाली झङ्कारैः शङ्कराद्रे शिखरशतदरी पूरयन् भूरि घोषैः शार्घसौवर्णशैलप्रतिमपृथुवपु सर्वविघ्नापहर्ता शर्वाण्याः पूर्वसूनुः स भवतु भवतां स्वस्तिदो हस्तिवक्त्रः यः पुण्यैर्देवतानां समजनि शिवयो श्लाघ्य वीर्यकमत्या यन्नाम्नि श्रूयमाणे दितिजभट्टघट्टा भीतिभारं भजन्ते भूयात् सोऽयं विभूत्यै निशितशरशिखा पाटित क्रौञ्चशैलः
संसारागाधकूपोदरपतित समुत्तारकस्तारकारिः आरूढ प्रौढवेगप्रविजितपवनं तुङ्गतुङ्गं तुरङ्गं चैलं नीलं वसान करतलविलसत् काण्डकोदण्डदण्डः रागद्वेषादिनानाविध मृगपटलीभीतिकृद्भूतमर्ता कुर्वन्नाघेटलीलां परिलसतु मनक्कानने मामकीने अम्भोजाभ्यां च रम्भारथचरण लताद्वन्द्व कुम्भीन्द्रकुम्भैर्बिम्बेनेन्दोश्च कम्बोरुपरि विलसता विद्रुमेणोत्पलाभ्याम् अम्भोदेनापि सम्भावितमुपजनिताडम्बरं शम्बरारे शम्भो सम्भोगयोग्यं किमपि धनमिदं सम्भवेत् सम्पदेनः वेणी सौभाग्यविस्मापिततपनसुताचारु वेणीविलासान् वाणी निर्धूतवाणी करतलविधृतोदार वीणाविरावान् एणी नेत्रान्तभङ्गी निरसन निपुणापाङ्ग कोणानुपासे शोणान् प्राणानुदूढप्रतिनव सुषमा कन्दलान् इन्दुमौले नृत्तारम्भेषु हस्ताहतमुरज धिमिधिकृतैरत्युदारैर्चित्तानन्दं विधत्ते सदासि भगवत सन्ततं यः सनन्दी चण्डीशाद्यास्तथान्ये चतुरगुणगणप्रीणितस्वामि सक्तारोत्कर्षोद्यत्प्रसादा प्रमथपरिवृढा सन्तु सन्तोषिणो न मुक्तामाणिक्यजालैः परिकलित महासालमालोकनीयं प्रत्युक्तानर्धरत्नैर्दिशि दिशि भवनैः कल्पितैर्दिक्पतीनाम् उद्यानैरद्रिकन्या परिजनवनितामाननीयै परितं हृद्यं हृद्यस्तु नित्यं मम भुवनपतेर्धाम सोमार्धमौले स्तम्भैर्जम्भारिरत्नप्रवर विरचितैः सम्भृतोपान्तभागम् शुम्भत्सोपानमार्गं शुचिमणिनिचयैर्गुम्फितानल्पशिल्पम् कुम्भैः सम्पूर्णशोभं शिरसि सुघटितैः शातकुम्भैरपङ्कैः शम्भो सम्भावनीयं सकलमुनिजनैः स्वस्थितं स्यात् सदा नः न्यस्तो मध्ये सभाया परिसरविलसत्पाद पीठाभिरामो हृद्यपादैश्चतुर्भिः कनकमणिमयैरुच्चकैरुज्ज्वलात्मा वासो रत्नेन केनाप्यधिकमृदुतरेणास्तृतो विस्तृतश्रीपीठः पीडाभरं न शमयतु शिवयो स्वैरसंवासयोग्य आसीनस्याधिपीठं त्रिजगदधिपतेरङ्घ्रि पीठानुशक्तो पातु
मधोजा भोगभाजौ परिमृदुलतलोल्लासि पद्माभिलेखौ पातां पादावुभौ तौ नमदमर किरीटोल्लसच्चारुहीर श्रेणीशोणायमानोन्नत नखदशकोद्भासमानौ समानौ यन्नादो वेदवाचां निगदति निखिलं लक्षणं पक्षिकेतुर्लक्ष्मीसंभोगसौख्यं विरचयति ययोश्चापरे रूपभेदे शम्भो सम्भावनीये पदकमलसमासङ्ग तस्तुङ्गशोभे माङ्गल्यं न समग्रं सकलसुखकरे अङ्गे शृङ्गारयोनि सपदि शलभता नेत्रवह्नौ प्रयाते शत्रुरुधृत्य तस्मादि क्षुधियुगमधोऽन्यस्तमग्रे किमेतत् शङ्कामित्थं न दानममर परिषदा अन्तरङ्गकोरयत्त सङ्घातं चारुजङ्घायुगमखिलपतेरं हसा संहरेन्नः जानुद्वन्द्वेन मीनध्वजनृवर समुद्गोपमानेन साकं राजन्तौ राजरम्भाकरिकर कनकस्तम्भभावनीयौ ऊरू गौरीकराम्भोरुह सरससमामर्दनानन्दभाजौ चारुदुरीक्रियेतां दुरितमुपचितं जन्म जन्मान्तरेणः आमुक्तानर्घरत्नप्रकरकरपरिष्वक्त कल्याणकाञ्चीदाम्ना बद्धेन दुग्धद्युतिनिचयमुषाचीन पट्टाम्बरेण संवीते शैलकन्यासुचरित परिपाकायमाने नितम्बे नित्यं नर्नतृचित्तं मम निखिलजगत्स्वामिन सोममौले सन्ध्याकालानुरज्य दिनकरसरुचा कालधौतेन गाढम् व्यानग्धस्निग्धमुग्ध सरसमुदरबन्धेन वीतोपमेन उद्दीप्रै सुप्रकाशैरुपचितमहिमा मन्मथारैरुदारो मध्यो मिथ्यार्थसन्ध्यं मम दिशतु सदा सङ्गतिं मङ्गलानाम् नाभीचक्रालवालान्नव नव सुषमादोहद श्रीपरितादुत् गच्छन्ति पुरस्तादुदर पथमतिक्रम्य वक्षप्रयान्ति श्यामा कामागमार्थ प्रकथनलिपिवद्भासते यानि कामं सा मां सोमार्धमूले सुखयतु सततं रोमवल्लीमतल्ली आश्लेषेष्वद्रिजाया कठिनकुचतटीलिप्तकाश्मीरपङ्क व्यासङ्गाद्यदुद्यत् अर्कद्युतिभिरुपचित स्पर्धमुद्यामहृद्यम् दक्षारातेरुदूढ प्रतिनवमणिमालावली भासमानं वक्षो विक्षोभिताघं सततनतिजुषां रक्षता दक्षतं नः वामाङ्के विस्फुरन्त्या करतलविलसच्चारु रक्तोत्पलाया कान्ताया वामवक्षोरुहभर
शिखरोन्मर्दनव्यग्रमेकम् अन्यां स्त्रीनप्युदारान्वरपरशु मृगालङ्कृतानिन्दुमौलेर्बाहूना बद्धहेमाङ्गद मणिकटकानन्तरा लोकयामः सम्भ्रान्ताया शिवाय पतिविलयभिया सर्वलोकोपतापात् संविग्रस्यापि विष्णुसरभसमुभयोर्वारणप्रेरणाभ्याम् मध्ये त्रैशङ्कवीयामनुभवति दशां यत्र हालाहलोष्णा सोऽयं सर्वापदां न शमयतु निचयम् नीलकण्ठस्य कण्ठः हृत्यैरन्द्रीन्द्रकन्या मृदुदशनपदैर्मुद्रितो विद्रुमश्रीरुद्यो तन्त्यानितान्तम् धवलधवलयो मिश्रितो दन्तकान्त्या मुक्ता माणिक्यजालव्यक्तिकरसदृशा तेजसा भासमान सद्यो जातस्य दद्यादधरमणिरसौ सम्पदां सञ्चयं नः कर्णालङ्कारनानामणिनिकररुचां सञ्चयैरञ्चितायां वर्ण्यायां स्वर्णपद्मोदरपरिविलसत् कर्णिका सन्निभायाम् पधत्यां प्राणवायो प्रणतजनहृदम्भोजवासस्य शम्भोर्नित्यं नश्चित्तमेद विचरयतु सुखे नासिकां नासिकायाम् अत्यन्तं भासमाने रुचिरतररुचां सङ्गमात् सन्मणीनाम् उद्यचण्डां शुधामप्रसरनिरसन स्पष्टदृष्टापदाने भूयास्तां भूतयेन करिवरजैन कर्णपाशावलम्बे भक्ताली भालसज्जनिमरणलिपे कुण्डले कुण्डले ते याभ्यां कालव्यवस्था भवति तनुमतां यो मुखं देवतानां येषामाहुस्वरूपं जगति मुनिवरा देवतानां त्रयीं ताम् रुद्राणी वक्त्रपङ्केरुह सततविहारोत्सुकेन्दीवरेभ्यः स्तेभ्यस्त्रिभ्यः प्रणामाञ्जलिमुपरचये त्रीक्षणस्येक्षणेभ्यः वामं वामाङ्कगाया वदनसरसिजे व्यावलद्वल्लभाया व्यानम्रेष्वन्यदन्यत् पुनरलिकभवं वीतनिःशेषरौक्ष्यम् भूयो भूयोऽपि मोदान्निपतदति दया शीतलं चूतबाणे दक्षारीरीक्षणानां त्रयमपहरतादाशु तापत्रयं नः यस्मिन्नर्धेन्दुमुग्धद्युति निचयतिरस्कारनिस्तन्द्रकान्तौ काश्मीरक्षोदसङ्कल्पितमिव रुचिरं चित्रकं भाति नेत्रम् तस्मिन्नुल्लीलचिल्लीनटवर तरुणीलास्यरङ्गायमाणे कालारे फालदेशे विहरतु हृदयं वीतचिन्तान्तरं नः स्वामिन् गङ्गामिवाङ्गीकुरु तत शिरसा मामपीत्यर्थयन्ति
धन्यां कन्यां घरांशो शिरसि वहति किं द्वेषकारुण्यशाली इत्थं शङ्कां जनानां जनयदति घनं कैशिकं कालमेघ छायं भूयादुदारं त्रिपुरविजयिन श्रेयसे भूयसेन शृङ्गाराकल्पयोग्यै शिखरि वरसुता सत्सखी हस्तलूनै सूनैराबद्धमालावलि परिविलसत्सौरभा कृष्टभृङ्गं तुङ्गं माणिक्यकान्त्या परिहसित सुरावासशैलेन्द्रशृङ्गं सङ्घं न सङ्कटानां विघटयतु सदा काङ्कटीकं किरीटम् वक्राकारकलङ्की जडतनुरहमप्यङ्घ्रिसेवानुभावा उत्तं सत्वं प्रयात सुलभतर घृणास्यन्दिनश्चन्द्रमौले तत्सेवन्तां जनौघा शिवमिति निजयावस्थयैव ब्रुवाणं वन्दे देवस्य शम्भोर्मुकुट सुघटितम् मुग्धपीयूषभानुं कान्त्या सम्फुल्लमल्लीकुसुमधवलया व्याप्य विश्वं विराजन् वृत्ताकारो वितन्वन्मुहुरपि च परां निर्वृतिं पादभाजां सानन्दं नन्दिदोष्णा मणिकटकवता वाह्ममानपुरारे श्वेतच्छत्राख्य शीतद्युतिरपहरतादस्तापदानः दिव्याकल्पोज्ज्वलानां शिवगिरिसुतयो पार्श्वयोराश्रितानां रुद्राणी सत्सखीनामतितरल कटाक्षाञ्चलैरञ्चितानाम् उद्विल्लद्बाहुवल्ली विलसनसमये चामरान्दोलनीनामुद्भूत कङ्कणालीवलयकलकलो वारयेदापदो नः स्वर्गौकसुन्दरीणां सुललितवपुषां स्वामि सेवापराणां वल्गद्भूषाणि वक्त्राम्बुज परिविगलन्मुग्धगीतामृतानि नित्यं नृत्तानुपासे भुजविद्युति पदन्यासभावावलोक प्रत्युद्यत्प्रीतिमाद्यत् प्रथमनटनटी दत्तसम्भावनानि स्थानप्राप्त्या स्वराणां किमपि विशदता व्यञ्जयन्मञ्जुवीणास्वानावच्छिन्नतालक्रमममृतम् इवास्वाद्यमानं शिवाभ्यां नानारागातिहृत्यं नवरसमधुरस्तोत्रजातानुविद्धं गानं वीणामहर्षे कलमतिललितं कर्णपूरायतां नः चेतो जातप्रमोदं सपदि विदधति प्राणिनां वाणिनीनां पाणिद्वन्द्वाग्रजाग्रत् सुललितर्णितस्वर्णतालानुकूला स्वीया रावीणपाथोधररवपटुना नादयन्ती मयूरी मायूरीं मन्दभावं मणिमुरजभवामार्जना मार्जयेन्नः देवेभ्यो दानवेभ्यः पितृमुनिपरिषत् सिद्धविद्याधरेभ्यः साध्येभ्यश्चारणेभ्यो मनुजपशुपतज्जातिकीटादिकेभ्यः श्रीकैलासप्ररूढास्त्रिणविटपि मुखाश्चापि सन्ति तेभ्यः
सवभ्यो निर्विचारं नदीमुपरचये शर्वपादाश्रयेभ्यः ध्यायायन्नित्यं प्रभाते प्रतिदिवसमिदं स्तोत्ररत्नं पठेद्यः किं मा ब्रूमस्तदीयं सुचरितमथवा कीर्तयामः समासात् सम्पज्जातं समग्रं सदसि बहुमतिं सर्वलोकप्रियत्वं सम्प्राप्यायुषतान्ते पदमयति परब्रह्मणो मन्मथारे इति श्रीमत्परमहंस परिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्कराचार्यस्य कृतं शिवपादादिकेशान्तवर्णनस्तोत्रं सम्पूर्णम्।